Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. Today we will chant Gajendra Moksha Stuti. Chanting the Gajendra Moksha Stotra is believed to bring various benefits, including overcoming life's difficulties, removing negativity and obstacles, calming the mind, and cultivating devotion to Lord Vishnu. It is also thought to help with financial troubles, resolve conflicts, and bring peace to ancestors' spirit. श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समादाय मनो हृदि जजाप परमं चाप्यं प्राग्जन्मन्यनु सीक्षितम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समादाय मनो हृदि जजाप परमं चाप्यं प्राग्जन्मन्यनु सीक्षितम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम् श्री गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादि बीजाय परेशायाभि धीमहि श्री गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादि बीजाय परेशायाभि धीमहि श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभि धीमहि यस्मिन्निदं यतश्चेदम् एनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यस्मिन्निदं यतश्चेदम् एनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यस्मिन्निदं यतश्चेदम् एनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनीदं निजमाय यार्पितं क्वचित् विभातं क्व च तत् तिरोहितम् अविद्ददृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः यः स्वात्मनीदं निजमाय यार्पितं क्वचित् विभातं क्व च तत् तिरोहितम् अविद्ददृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः यः स्वात्मनीदं निजमाय यार्पितं क्वचित् विभातं क्व च तत् तिरोहितम् अविद्ददृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु
पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेभि विराजते विभुः कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेभि विराजते विभुः कालेन पञ्चत्वं मितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेभि विराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः स मावतु न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः स मावतु न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः स मावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूताः सुहृदः स मे गतिः दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूताः सुहृदः स मे गतिः दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूताः सुहृदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तदापि लोकाप्यय सम्भवाय यः स्वमायया तान्यनुकालमृच्छति न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तदापि लोकाप्यय सम्भवाय यः स्वमायया तान्यनुकालमृच्छति न
विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तदापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.